श्री सीतारामचंद्राभ्यां नमः। श्रीमद्वाल्मीकीय रामायणं बालकांडं द्वितीयः सर्गः। नारदस्य तु तद्वाक्यं श्रुत्वा वाक्यविशारदः पूजयामास धर्मात्मा सह शिष्यो महामुनिं। यथावत् पूजितस्तेन देवर्षिर्नारदस्तथा आपृच्छेवाभ्यनुज्ञातः स जगाम विहायसं। समुहूर्तं गते तस्मिन् देवलोकं मुनिस्तदा जगाम तमसा तीरं जाह्नव्यास्त्यविदूरतः। स तु तीरं समासाद्य तमसायामुनिस्तदा शिष्यमाह स्थितं पार्श्वे दृष्ट्वा तीर्थमकर्दमम्। अकर्दमम् इदं तीर्थं भरद्वाज निशामया रमणीयं प्रसन्नाम्बु सन्मनुष्यमनो यथा। न्यस्यतां कलशस्तात दीयतां वल्कलं मम इदमेवावगाहिष्ये तमसा तीर्थमुत्तमम्। एवमुक्तो भरद्वाजो वाल्मीकेन महात्मना प्रायच्छत् मुनेस्तस्य वल्कलं नियतो गुरोः। सशिष्यहस्तादादाय वल्कलं नियतेन्द्रियः विचचारः पश्यंस्तत् सर्वतो विपुलं वनम्। तस्याभ्यासे तु मिथुनं चरन्तमनपायिनं ददर्श भगवांस्तत्र क्रौञ्चयोश्चारुनिः स्वनम्। तस्मात्तु मिथुनादेकं पुमांसं पापनिश्चयः जघान वैरनिलयो निषादस्तस्य पश्यतः। तं शोणितपरिताङ्गं चेष्टमानं महीतले भार्या तु निहतं दृष्ट्वा रुराव करुणां गिरम्। वियुक्ता पतिना तेन द्विजेन सहचारिणा ताम्रशीर्षेण मत्तेन पत्रिणा सहितेन वै। तथाविधं द्विजं दृष्ट्वा निषादेन निपातितं ऋषिर्धर्मात्मनस्तस्य कारुण्यं समपद्यत। मा निषाद प्रतिष्ठां त्वमगमः शाश्वतीः समाः यत्क्रौञ्च मिथुनादेकम् अवधीः काममोहितम्। तस्येत्थं ब्रुवतश्चिन्ता बभूव हृदि वीक्षतः शोकार्तेनास्य शकुनेः किमिदं व्याहृतं मया। चिन्तयन् स महाप्राज्ञः चकार मतिमान्मतिम् शिष्यं चैवाब्रवीद्वाक्यम् इदं स मुनिपुङ्गवः। पादबद्धोऽक्षरसमः तन्त्रीलयसमन्वितः शोकार्तस्य प्रवृत्तो मे श्लोको भवतु नान्यथा। शिष्यस्तु तस्य ब्रुवतो मुनिर्वाक्यमनुत्तमम् प्रतिजग्राह सन्तुष्टः तस्य तुष्टो भवन्मुनिः। सोऽभिषेकं ततः कृत्वा तीर्थे तस्मिन् यथाविधि
तमेव चिन्तयन्नर्थम् उपावर्तत वै मुनिः। भरद्वाजस्ततः शिष्यो विनीतः श्रुतवान् गुरोः। कलशं पूर्णमादाय पृष्ठतोऽनुजगामः। स प्रविश्याश्रमपदं शिष्येण सह धर्मवित्। उपविष्टः कथाश्चान्याः चकार ध्यानमास्थितः। आजगाम ततो ब्रह्मा लोककर्ता स्वयं प्रभुः। चतुर्मुखो महातेजा द्रष्टुं तं मुनिपुङ्गवम्। वाल्मीकिरथ तं दृष्ट्वा सहसोत्थाय वाग्यतः। प्राञ्जलिः प्रयतो भूत्वा तस्थौ परमविस्मितः। पूजयामास तं देवं पाद्यार्घ्यासनवन्दनैः। प्रणम्य विधिवच्चैनं पृष्ट्वा चैव निरामयम्। अथोपविश्य भगवान् आसने परमार्चिते। वाल्मीकये च ऋषये सन्दिदेशासनं ततः। ब्रह्मणा समनुज्ञातः सोऽप्युपाविशदासने। उपविष्टे तदा तस्मिन् साक्षाल्लोकपितामहे। तद्गते नैव मनसा वाल्मीकिर्ध्यानमास्थितः। पापात्मना कृतं कष्टं वैरग्रहणबुद्धिना। यत्तादृशं चारुरवं क्रौञ्चं हन्यादकारणात्। शोचन्नेव पुनः क्रौञ्चीम् उपश्लोकमिमं जगौ। पुनरन्तर्गतमना भूत्वा शोकपरायणः। ताम् उवाच ततो ब्रह्मा प्रहसन् मुनिपुङ्गवम्। श्लोक एवास्त्वयं बद्धो नात्र कार्या विचारणा। मच्छन्दादेव ते ब्रह्मन् प्रवृत्तेऽं सरस्वती। रामस्य चरितं कृत्स्नं कुरु त्वं ऋषिसत्तम। धर्मात्मनो भगवतो लोके रामस्य धीमतः। वृत्तं कथय धीरस्य यथा ते नारदाच्छ्रुतम्। रहस्यं च प्रकाशं च यद्वृत्तं तस्य धीमतः। रामस्य सह सौमित्रे राक्षसानां च सर्वशः। वैदेह्याश्चैव यद्वृत्तं प्रकाशं यदि वारः। तच्चाप्यविदितं सर्वं विदितं ते भविष्यति। न ते वागनृता काव्ये काचिदत्र भविष्यति। कुरु राम कथां पुण्यां श्लोकबद्धां मनोरमां। यावस्थास्यन्ति गिरयः सरितश्च महीतले। तावद् रामायण कथा लोकेषु प्रचरिष्यति। यावद् रामस्य च कथा त्वत्कृता प्रचरिष्यति। तावद्दूर्ध्वमधश्च त्वं मल्लोकेषु निवत्स्यसि। इत्युक्त्वा भगवान् ब्रह्मा तत्रैवान्तर्धीयत। ततः स शिष्यो भगवान् मुनिर्विस्मयमाययौ। तस्य शिष्यास्ततः सर्वे जगुः श्लोकमिमं पुनः। मुहुर्मुहुः प्रीयमाणाः प्राहुश्च भृशविस्मिताः। समाक्षरैश्चतुर्भिर्यः पादैर्गीतो महर्षिणा। सोऽनुव्याहरणाद् भूयः
शोकः श्लोकत्वमागतः तस्य बुद्धिरियं जाता महर्षेर्भावितात्मनः कृत्स्नं रामायणं काव्यम् ईदृशैः करवाण्यहम् उदारवृत्तार्थपदैर्मनोरमैः तदास्य रामस्य चकार कीर्तिमान् समाक्षरैः श्लोकशतैर्यशस्विनो यशस्करं काव्यमुदारदर्शनः तदुपगतसमाससन्धियोगम् सममधुरोपनतार्थवाक्यबद्धम् रघुवरचरितं मुनिप्रणीतं दशशिरसश्च वधं निशामयध्वम् इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये बालकाण्डे द्वितीयः सर्गः।